अथ अष्टम सर्गः तस्य चैवं प्रभावस्य धर्माज्ञस्य महात्मनः सुतार्थं तस्य मानस्य नासिद् वंशकरः सुतः चिन्तयानस्य तस्यैवं बुद्धिरासीन् महात्मनः सुतार्थं वाजिमेधेन किमर्थं न यजाम्यहं स निश्चतां मतिर्कृत्वा यष्ट्यव्यामीति बुद्धिमान् मन्त्रिभिः सह धर्मात्मा सर्वैरपि कृतात्मभिः ततो ब्रवीन् महातेजः सुमन्त्रं मन्त्रिसत्तमा शीघ्रमानाय मे सर्वान् गुरुंस्तान् सुपुरोहितान् ततः सुमन्त्रस्त्वरितं गत्वा त्वरितविक्रमः समानयत् स तान् सर्वान् समस्तान् वेदपारगान् सुयज्ञं वामदेवं च जावालीमथ काश्यपं पुरोहितं वशिष्ठं च ये चापन्ये द्विजोत्तमः तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा इदं धर्मार्थसहितं लक्षणं वचनब्रवीत् मम लालप्यमानस्य सूतार्थं नास्ति वै सुखं तदर्थं हयमेधेन यक्ष्यामीति मतिर्मम तदहं यष्टुमिच्छामि शास्त्रदृष्टेन कर्मणा कथं प्राप्स्यामहं कामं बुद्धिरत्र विचिन्त्यतां ततः स्याधीति तद्वाक्यं ब्राह्मणः प्रत्यपूजयन् वसिष्ठप्रमुखः सर्वे पार्थिवस्य मुखेरितं उचुश्च परमप्रीतः सर्वे दशरथं वचः संभारा संभ्रियन्तां ते तुरगश्च विमुच्यतां सरयाश्चोत्तरे तीरे यज्ञभूमिर्विधीयतां सर्वथा प्राप्स्यसे पुत्रा नभिप्रेतांश्च प्रार्थिव यस्य ते धार्मिकी बुद्धि रियं पुत्रार्थमागता ततस्तुष्टो भवद्राजा श्रुत्रै तद्द्विजभासितम् अमात्याना ब्रवीद्राजा हर्षव्याकुललोचनः संभारः संभ्रियन्तां मे गुरुणां वचनादिह समर्थाधिष्ठितश्चाक्षः सोपाध्यायो विमुच्यतां सरयाश्चोत्तरे तीरे यज्ञभूमिर्विधेयतां शान्तयश्चापि वर्धन्तां यथा कल्पं यथाविधि शक्यः प्राप्तुमयं यज्ञः सर्वेणापि महीक्षिता नापराधो भवेत् कष्टो यद्यस्मिन् क्रतुसत्तमे छिद्रं हि मृगयन्ते स्म विद्वांसो ब्रह्मराक्षसः विधिहीनस्य यज्ञस्य सद्यः कर्ता विनश्यति तद्यथा विधिपूर्वं मे क्रतुरेष समाप्यते तथा विधानं क्रियतां समर्थः साधने स्विति तथेति चाब्रुवन् सर्वे मन्त्रेणः प्रतिपूजितः पार्थिवेन्द्रस्य तद्वाक्यं यथा पूर्वं निशम्यते तथा द्विजास्ते धर्मज्ञा वर्धयन्तो निपोत्तमम् अनुज्ञातास्ततः सर्वे पुनर्जग्मुर्यथागतं विसर्जयित्वा तान् विप्रान् सचिवानि निदब्रवीत् विसर्जयित्वा तान् विप्रान् सचिवानीदमब्रवीत् ऋत्विग्भिरूपसन्दिष्टो यथावत् क्रतुराप्यताम् इत्युक्त्वा नृपसार्दूलः सचिवान् समुपस्थितान् विसर्जयित्वा स्वं वेश्म प्रविशं महामतिः तत्स गत्वा तां पत्नीर्नरेन्द्रो हृदयं गमः उवाच दीक्षां विसत यक्षेऽहं सूतकारणात् तासां तेनातिकान्तेन वचनेन सुवर्चसां मुखपद्मान् पशोन्भन्त पद्मानीव हिमालये इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे अष्टमः सर्गः।